शङ्कराय शङ्कराय रमयस्कराय शङ्करायेति शङ्कराय चमयस्कराय मयस्कराय चमयस्कराय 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 मयस्कराय चमयस्कराय मयस्कराय च नमो नमश्च मयस्कराय मयस्कराय च नमः मयस्करायेति मयः कराय च नमो नमस्त च नमः शिवाय शिवाय नमस्त च नमः शिवाय नमः शिवाय शिवाय नमो नमः शिवाय च शिवाय नमो नमः शिवाय च शिवाय च शिवाय शिवाय च शिवतराय शिवतराय च शिवाय शिवाय च शिवतराय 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 च शिवतराय च शिवतराय च शिवतराय च शिवतराय च शिवतराय शिवतराय च नमो नमश्च शिवतराय शिवतराय च नमः शिवतरायेति शिवतराय च नमो नमश्च च नमस्तीर्थ्याय तीर्थ्याय नमश्च च